ओम श्री गुरुभ्यो नमः। ओम क्रीं ओं श्री दक्षिणकालिकायै नमः। श्रीदेव्युवाच देवेश परमेशान भक्तानुग्रहकारक कुलधर्मृता वीरा तेषां सिद्धिश्च कारणं ब्रूहि मे कृपया शम्भो तव प्रीतिर्ममोपरि साधकानां हितार्थाय भक्तिमुक्तिप्रदायकम् ईश्वरोवाच शृणु प्रिये प्रवक्ष्यामि गुह्यात् गुह्यतरमहत् लोकोपकारकं प्रश्नं न केनापि पुरा कृतम् अद्य प्रभृति कस्यापि नाख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्राराधनतत्पराः न तेषां जायते सिद्धि मन्त्रिर्वाचक्रपूजनैः तस्माद् गुरुवाभिघानत्वमज्ञात्वा क्रियते जपाः वृथा श्रमो भवेत् तस्य न सिद्धियन्त्रपूजने गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्येन तदप्रव्यं न वक्तव्यं वरानने। ओम अस्य श्री गुरुकवचस्य परमशिवऋषिः अनुष्टुप्छन्दाः श्री शिवादि गुरुदेवता ह्यों हंसः क्षमलवायुं बीजं क्षमलवरयि शक्तिः हंसः सोऽहं कीलकं समस्तगुरुमण्डलप्रीतये पाठे अभिषेके विनियोगाः। ओम हसामङ्गुष्ठाभ्यां नमः हसीं तर्जनीभ्यां नमः हसों मध्यमाभ्यां नमः हसैमनामिकाभ्यां नमः हसौ कनिष्ठिकाभ्यां नमः हसः कर्तलकर्विष्ठाभ्यां नमः हसां हृदयाय नमः हसीं शिरसे स्वाहा हसों शिखायै वषट् हसः कवचाय हुं हसौ नेत्रत्रयाय वौषट् हसस्राय फट् श्रीदिव्यसिद्धमनुजैर्गुरुमूर्तिचित्ते संसारदाहशमनं द्विभुजं त्रिनेत्रां वामाङ्गशक्तिसकलाभरणैः विभूषां ध्याये जपे सकलसिद्धिफलप्रदं च। ओम प्रकाशानन्दनाथश्च शिखायां पातु मां सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदेव्यानन्दनाथो नित्यभालं च रक्षतु कौलेश्वरानन्दनाथो नेत्रे रक्षतु सर्वदा शुक्लेश्वरानन्दनाथः क्षोत्रे रक्षतु सर्वदा कुलेश्वरानन्दनाथो नासिकायां च रक्षतु कामेश्वरानन्दनाथो मुखपातु सदन्तकं दिव्यौघसप्तकं देवी पातु सर्वशिरस्तथा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरुवप्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं किल्लनानन्दनाथ गुरुः रक्षयेत वामबाहुकं समयानन्दनाथश्च समस्तहृदयेवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु येषु स्थानेषु सिद्धौदा रक्षन्तु सर्वसन्दिषु आधारे पातु मानौघा गुरुवे कुलनायकै गगनानन्दनाथश्च अवतु लिङ्गमण्डले विश्वानन्दनाथ गुरुः मम गुह्यं च रक्षतु विमलानन्दनाथश्च द्वयोरुरक्षयेत् सदा मदनानन्दनाथश्च द्वैजङ्घे पातु सर्वदा भुवनानन्दनाथश्च गुल्फयोः पातु सर्वदा श्रीलीलानन्दनाथश्च रक्षेते पादपृष्ठतः परमानन्दनाथश्च रक्षयेत् च पृथ्वीषु च परम गुरुनाथश्च सलीलेमं रक्षतु स्वात्मानन्दनाथ गुरुः पादाङ्गुलीषु रक्षतु कल्लोलानन्दनाथश्च रक्षेद् पादतले तथा इत्येव मानवौघा च नशैनभ्यादिपादियोः गुरुर्मे रक्षेत् पृथिव्यां सलीले परमो गुरु परात्पर गुरुरग्नो रक्षयेत् मम सर्वदा परमेष्ठे गुरुश्चैव रक्षयेद् वायुमण्डले शिवादि गुरवः साक्षादाकाशे मम रक्षतु इंद्रयो गुरुः पातु पूर्वे अग्नया गुरुरग्नयाः दक्षे गुरुर्यमः पातु नैऋत्यां गुरुनैऋते वरुणो गुरुः पश्चिमे च वायव्यां मारुतो गुरुः उत्तरोर्गुरुधन्दो ईशान्यामीश्वरो गुरुः ऊर्ध्वै पातु गुरुर्ब्रह्मा चानन्तो गुरुरप्यदाः एवं दशदिशो रक्षेदिन्द्रादा गुरवस्तथा शिरःपादादिपर्येतं पातु दिव्यौघसिद्धयाः मानवौधा स गुरवः पिण्डं व्यापकतस्तथा सर्वत्र गुरुरूपेण दृश्यते साधकोत्तम आत्मानं गुरुरूपं तु ध्यायेत् मन्त्रं विदुत्तमम् इत्येवं गुरुकवचं ब्रह्मणोऽप्यात् दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये
पूजाकाले पठेदस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं प्रदं सर्वतीर्थफलं देवी पठ्यते कवचं गुरोः अष्टगन्धेन भूर्जेन लिख्यते मन्त्रसंयुतं कवचं गुरुपङ्क्त्यास्तु भक्त्या च शुभो वसदे पूज्यते धूपदीपादैः सुधापेशतसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः गुरुचेतसः धारयेत् कवचं देवी ग्रहभूतभयं नहि पठयेत् यस्ति कालं हि समुक्तो भवबन्धनात् इत्येवं गुरुकवचं परात् परादिवौकशां सिद्धौघामान् बौधा च दिव्यौघात्रमशस्तथा परात् पर गुरुः काष्ठा गुरुः सुप्रीतिपूर्वकं भक्तादेशुकमन्त्ररूपटितं चिताम्बुजे श्रीगुरु ध्यात्वा श्रीरचलाङ्कवित्वं परचान्ते मुक्तिप्रदं कार्यात् कार्याणतः पृथिग्विरचितं शास्त्रोत्तरं श्रीपदं वाचानं परमं सुरम्यकवचं नित्यपठितमानव ॐ श्रीमहागमसारे विश्वसारोद्धारम् ईश्वर पार्वती संवादे श्रीगुरुकवचं सम्पूर्णं श्रीगुरुदेवतार्पणमस्तु। ओम अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधाराय मूर्तये ब्रह्मणे नमः। ओम ऋषय ऊचु गुह्याद्गुह्यतरं सारं गुरुगीता विशेषताः तत्प्रसादात् श्रोतव्या तत्सर्वब्रूहि सूतनाः। सूतुवाच कैलासशिखरे रम्ये भक्तिसाधनहेतवे प्रणम्य पार्वती भक्ता शङ्करं परिपृच्छति। श्रीपार्वती उवाच ओं नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदेहि मे भगवन् सर्वधर्मज्ञर्वृतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमं केन मार्गेण भूस्वामिन् देहि ब्रह्ममयो भवेत् तं कृपा कुरु मे स्वामी नमामि चरणौ तव। श्रीमहादेव उवाच यस्य देवे पराभक्ति यथा देवे तथा गुरौ कस्यैतैकतदायर्था प्रकाशन्ते महात्मनः मम रूपासि देवी त्वं तत्प्रीत्यर्थं वदाम्यहं लोकोपकारक प्रश्नो न केनापि कृतः पुरा यो गुरु स शिव प्रोक्तो य शिव सद्गुरु स्मृतः विकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगाः दुर्लभं तुषु लोकेषु तत्शृणुष्व वदाम्यहं गुरुं ब्रह्म विना नान्यत् सत्यं सत्यं वरानने वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्यानां स्मृतिरुच्चाटनादिकं शैवशाक्तकमादीनि अन्ये च बहवो मताः अपभ्रंश समस्ताना जीवानां भ्रान्तचेतसां जपोस्तपोव्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थ भवेत् प्रिये गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभात् प्रयत्नस्तु कर्तव्यश्च मनीषिवाः गूढविद्या जगन्माया देहमज्ञानसम्भवं विज्ञानं तत्प्रसादेन गुरुशब्देन कथ्यते गतङ्घ्रीकमलद्वन्द्वन्द्वन्दतापनिवारकं तारकं भवसिन्धौ च श्रीगुरुं प्रणमाम्यहं देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थ वदामि ते सर्वपापविशुद्धात्मा श्रीगुरुः पादसेवनात् सर्वतीर्थावगाः च सम्प्राप्नोति फलं नराः गुरुपादोदकं पीत्वा शेषं शिरसि धारयन् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसं गुरुपादोदकं सम्यक् संसाराणवतारकम् ज्ञानमूलहरणं जन्मकर्म निवारणं ज्ञानविज्ञानसिद्ध्यर्थं गुरुपादोदकं पिबेत् गुरुपादोदकं पानं गुरुरुच्छिष्टभोजनं गुरुर्मूर्ते सदा ध्यानं गुरुमन्त्रं सदा जपेत् स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनम् यदपादरेणु वै नित्यं कोऽपि संसारवारिधौ सेतुबन्धायते नाथ देशिकं तमुपास्महे यस्मादनुग्रहं लब्धा महदज्ञानमुत्सजे तस्मै सुदेशिकेन्द्राय नमश्चाभीष्टसिद्धये काशीक्षेत्रं निवासस्य जाह्नवी चरणोदकं गुरुर्विश्वेश्वर साक्षात् तारकं ब्रह्मनिश्चितं शिरपदाङ्कितं कृत्वा गयास्ते चाक्षयो वटाः तीर्थराजप्रयागौ सौ गुरुमूर्ते नमो नमः गुरुर्मूर्तिस्मरे नित्यं गुरुर्नाम सदा जपेत् गुरोराज्ञां प्रकुर्वीत गुरोरन्यन् भाव्ये गुरुभक्तिस्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोध्यानं सदा कुर्यात् नारी व स्वैरिणी यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत्सर्वपरित्यज्य गुरोरन्यन्य भाव्ये अनन्याचितं यत्नो ये सुलभं परमं सुखं तस्मात् सर्वप्रयत्नेन गुरुराराधनं कुरु गुरुभक्ते स्थिता विद्या गुरुभक्तया च लभ्यते त्रैलोक्ये स्फुटवक्तारो देवाद्य सुरपन्नगाः गुकारश्चान्धकारो हि
ऋकारस्तेजुच्यते अज्ञानग्रासकं ब्रह्म गुरुदैव न संशयाः गुकारश्चान्धकारस्तु ऋकारस्तन्निरोधकृत् अंधकार विनाशित्वा गुरुरत्यभिधीयते उकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वा गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादे गुणभास्कः ऋकारोऽस्ति परब्रह्म माया भ्रान्ति विमोचकम् एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभं हा हा हू हो गणश्चैव गन्धर्वादयश्च पूजितं ध्रुवं तेषां च सर्वेषां नासी तत्त्वं गुरुपरं गुरोराराधनं कार्यं स्वजीवित्वं निवेदयेत् आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन प्रदातव्यं गुरुसन्तोषकारणं कर्मणा मनसा वाचा सर्वदाराध्येत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लजो गुरुसान्निधौ शरीरमिन्द्रियं प्राणमर्थं स्वाजनबान्धवान् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदे गुरुरेको जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरुः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं सर्वश्रुते शिरोरत्न नीराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुं यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं स एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुं कृमिकीटभस्मविष्टा दुर्गन्धे मलमूत्रिकं श्लेष्मरक्तचामासवरानने संसार वृक्षमारूढ़ा पतन्ति नरकार्णवे तस्मादुद्धरते सर्वान् तस्मै श्रीगुरुवे नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुरेकं परं ब्रह्म तस्मै श्रीगुरुवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः स्थावरं जङ्गमं व्याप्तं यत् किश्चित् सचराचरं त्वं पदं दर्शितं येन तस्मै श्रीगुरुवे नमः चिन्मयं व्यापितं सर्वं त्रैलोक्यं सचराचरम् अस्तित्वं दर्शितः येन तस्मै श्रीगुरुवे नमः निमिषार्धादपाद्य वा यद्वाक्याद्वै विलोक्यते स्वात्मानं स्थिरमादत्ते तस्मै श्रीगुरुवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीत निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरुवे नमः निर्गुण निर्मलं शान्तं जङ्गमं स्थिरमेव च व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरुवे नमः त्वं पिता त्वं च मे माता त्वं बन्धुस्त्वं च देवता संसारप्रीतिभङ्गाय तस्मै श्रीगुरुवे नमः यत् सत्येन जगत् सत्यं यत् प्रकाशेन भाति यत् यदानन्देन नन्दन्ति तस्मै श्रीगुरुवे नमः यस्मिन् स्थितमिदं सर्वं भाति यद्भानुरूपतः यत्प्रीत्या प्रियपुत्रादि तस्मै श्रीगुरुवे नमः येन चेतता इदं चित्तं चेतते नराः जाग्रत् स्वप्न सुषुप्त्यादा तस्मै श्रीगुरुवे नमः यस्य ज्ञानदितं विश्वं न दश्यं भिन्नभेदतः सदैकरूपरूपाय तस्मै श्रीगुरुवे नमः यस्य ज्ञानं मतं यस्य न वेदसाः अनन्यभावभावाय तस्मै श्रीगुरुवे नमः यस्मै कारणरूपाय कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरुवे नमः नानारूपमिदं विश्वं न केनाप्यस्य भिन्नता कार्यकारणरूपाय तस्मै श्रीगुरुवे नमः ज्ञानशक्तिसमारूढ सत्त्वमाला विभूषिताः भुक्तिमुक्तिप्रदायताय तस्मै श्रीगुरुवे नमः अनेकजन्मसम्प्राप्त कर्मधर्मविदाहिने ज्ञानानलप्रभावेण तस्मै श्रीगुरुवे नमः शोषणं भवसिन्धु च दापनं सारसम्पदां गुरोपादोदकं यस्य तस्मै श्रीगुरुवे नमः न गुरुरधिकं तत्त्वं न गुरुरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरुवे नमः मन्नाथः श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः स्वात्मै च सर्वभूतात्मा तस्मै श्रीगुरुवे नमः गुरुरादिरनादिश्च गुरुपरं दैवतं गुरुमन्त्रसमो नास्ति तस्मै श्रीगुरुवे नमः एक एव परो बन्धुर्विषमे समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरुवे नमः गुरुमध्ये स्थितं विश्वं विश्वमध्ये स्थितं गुरुं गुरु विश्वं नमस्तेऽस्तु तस्मै श्रीगुरुवे नमः भवारण्यप्रविष्टस्य दिङ्गमोहभ्रान्तचेतसाः येन सन्दर्शितः पन्था तस्मै श्रीगुरुवे नमः तापत्रयाग्नितप्तानां शान्तप्राणिनां मुने श्रीगुरुदेव परा गङ्गा तस्मै श्रीगुरुवे नमः अज्ञानेन हिनाग्रस्ता प्राणिनस्तां चिकित्सकाः विद्यास्वरूपो भगवान् तस्मै श्रीगुरुवे नमः हेतवे जगतामेव संसाराणवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरुवे नमः ध्यानमूलं गुरुर्मूर्ति पूजामूलं गुरुः पदं मंत्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुः कृपा सप्तसागरपर्यन्तं तीर्थस्नानफलं यथा गुरोपादोदबिन्दो च सहस्रांशेन तत्फलं शिवेरुष्टे गुरुस्त्राता गुरुरुष्टेन कश्चन लब्धा कुलगुरुं सम्यक् गुरुमेव समाश्रयेत् मधुलुब्धो यथा भृङ्ग पुष्पात् पुष्पान्तरं व्रजेत् ज्ञानलुब्ध तथा शिष्यो गुरुवन्तरं व्रजेत् वन्दे गुरुपदद्वन्द्वं वाङ्मनोचितगोचरं श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम् उकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीत स्वरन्दं च योऽध्यात् गुरुः स्मृतः
त्रिनेत्रः शिवः साक्षात् द्विबाहुश्च हरिस्मृतः चतुर्वदनो ब्रह्मा श्रीगुरुः कथितप्रिये अयं मयाञ्जलिर्बद्धो दयासागरसिद्धये यदनुग्रहतो जन्तु चित्रसंसारमुक्तिभात् श्रीगुरुः परमं रूपं विवेकचक्षुषोमृतं मन्दभाग्यान् पश्यन्ति अन्धा सूर्योदयं यथा कुलानां कुलकोटीनां तालकस्तेन तत्क्षणात् एतस्तं सद्गुरुं ज्ञात्वा त्रिकालमभिषन्दयेत् श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यां दिशि नमस्कृत्यात् भक्त्या प्रतिदिनं प्रिये साष्टाङ्गप्रणिपातेन स्तुव नित्यं गुरुं भजेत् भजनासह्यमाप्नोति स्वस्वरूपमयो भवेत् दोर्भ्यापदिभ्यां च जानुभ्यां मृषा शिरसा दिशा मनसा वचसा चेति प्रणमोष्टाङ्ग उच्यते तस्यै दिशे सततमज्जलिरेश नित्यं प्रक्षिप्यते मुखरितैर्मधुरैः प्रसूनैः जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वस्थिते प्रलयनाटकनित्यसाक्षी अभ्यस्तैः किमु दीर्घकालविमलैर्व्याधिप्रदैः दुष्करैः प्राणायामशतैरनेककरणैर्दुःखात्मकैः दुर्जयैः यस्मिन्नभ्युदिते विनश्यति बले वायुः स्वयं तत्क्षणात् प्राप्यस्तत्सहजं स्वभावमनिशं सेवे त्वमेकं गुरुम् ज्ञानं विना मुक्तिपदं लभ्यते गुरुभक्तितः गुरुसामान्यतो नान्यत् साधनं गुरुमार्गिणां यस्मात् परतरं नास्ति नेति नेति वै श्रुतेः मनसा वचसा चैव सत्यमाराध्येत् गुरुं गुरुकृपाप्रसादेन ब्रह्मविष्णुमहेश्वराः सामर्थ्यं तत्प्रसादेन केवलं गुरुसेवया एव किन्नरगन्धर्वा पितृयक्षा सतम्बरुः मुनियोऽपि न जानन्ति गुरुशुश्रूषणे विधिं महाअहङ्कारगर्वेण तपोविद्याबलान्विताः भ्रमन्त्यस्मिन् संसारे घटयन्त्रं यथा घटाः न मुक्ता देवगन्धर्वा पितृयक्षास्तुचारणाः ऋषयः सिद्धदेवाद्याद्गुरुसेवापराङ्काः ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यकरं चैव भुक्तिमुक्तिप्रदायकं श्रीमत्परं ब्रह्मगुरुं स्मरामि श्रीमत्परं ब्रह्मगुरुं भजामि श्रीमत्परं ब्रह्मगुरुं वदामि श्रीमत्परं ब्रह्मगुरुं नमामि ब्रह्मानन्दं परं सुखदं केवलं ज्ञानमूर्तिं गन्धातीतं गगनसदृशं तत्त्वमच्छादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि हृदम्बुजे कर्णिकमध्यसंस्थं सिंहासने संस्थितदिव्यमूर्तिं ध्यायेत् गुरुं चन्द्रकलाप्रकाशं सच्चे सुखाभीष्टवरं दधानं श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं पूर्णकृपानिधानम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजभावयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि वन्दे गुरूणां चरणारविन्दं सन्दर्शितत्वां सुखाम्बुधीनां जनस्य येषां गालिकायमानं संसारहालाहलमोहशान्तै यस्मिन् सृष्टिस्थितिविध्वंसनिग्रहानुग्रहात्मकं हितं पञ्चमविधं शाश्वतभासते तं गुरुं भजे पादाब्जे सर्वसंसारदावानलविनाशकं ब्रह्मरन्ध्रे स्थिताम्भोज मध्यस्थं चन्द्रमण्डलम् एकथादित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वकोण च स्मरेतन्मध्यगं गुरुं नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरु ब्रह्म नमाम्यहं सकलभुवनसृष्टिः कल्पिता शेषपुष्टिः निखिलनिगम दृष्टिः सत्पदार्थैकसृष्टिः अवगुणपरमेष्टिः सत्पदार्थैकसृष्टिः भवगुणपरमेष्टिः मोक्षमार्गैकदृष्टिः सकलभुवनरङ्गस्थापनास्तम्भयष्टि सकरुणरसवृष्टि तत्त्वमाला समष्टि सकलसमयसृष्टि सच्चिदानन्ददृष्टि निवस्तु मयि नित्यं श्रीगुरु दिव्यदृष्टि न गुरुरधिकं न गुरुरधिकं न गुरुरधिकं न गुरुरधिकं शिवशास्नत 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 इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् इदमेव शिवं मम शास्नतो मम शास्नतो मम शास्नतो मम शास्नतः विदितं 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 विजनं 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 हरिशास्नतो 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 हरिशास्नतः एवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं तथा गुरुपदेशेन मुक्ता अहमिति भाव्येत् गुरुपदेशितेर्मार्गे मनः शुद्धिं तु कार्येत् अनित्यं खण्ड्येत् सर्वं यत्किञ्चिदात्मगोचरं ज्ञेयं सर्वमतीतस्य शास्त्रकोटिशतैरपि ज्ञानं ज्ञेयं समकृत्वा यथा नान्यद्वितीयकं किमक्तबहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्ति विना गुरुकृपां परां करुणाखड्गपातेन चित्वा पाशास्त्रकं शिशु सम्यगानन्दजनकः सद्गुरु सोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकान् घोरान् यावत् चन्द्रदिवाकरौ यावत् कल्पान्त
तको देहस्थावद्देवी गुरुं स्मरेत् गुरुलोपो न कर्तव्य स्वच्छन्दो यदि वा भवेत् ओंकारेण न वक्तव्यं प्रागिश्चै कदाचन गुरुरग्ने न वक्तव्यम् असत्यं तु कदाचन गुरु तंकृत्य हुंकृत्य गुरु सानिध्य भाषण अरण्ये निर्जले देशे स भवेत् ब्रह्म राक्षस गुरु कार्यं न लंघेत नापिष्टा कार्यमाचरेत् नैयोत्तिष्ठेत् विषये नत्वा गुरु सद्भाव शोमिताः न गुरुराष्ट्रमे कुर्यात् धूपानं परिसर्पणं दीक्षा व्याख्या प्रभुत्वादि गुरुराज्ञां न कार्ये नोपाश्रयं च पर्यङ्कं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यान्न लीलामुपरामपि गुरुणां सद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञां दिवारात्रौ दासवन्निवसेत् गुरौ अदत्तं न गुरुदव्यमुपभुञ्जित कर्हिचित् ततञ्च रङ्कवद्ग्राह्यं प्राणोप्यत्र न लभ्यते पादुकासनशय्यादि गुरूणां यदधिष्ठितं नमस्कुर्वीत तत्सर्वं पादाभ्यं न स्पृशेत् त्वचेत् गच्छतः पृष्ठतो गच्छेत् गुरुछायां न लङ्घयेत् नोल्बणं धारयेत् दोषं नालङ्कारास्थोल्बणां गुरुनिन्दाकरं दृष्ट्वा धावयेत् अथवा चेत् स्थानं वा तत्परित्याज्यं जिह्वा छेदाक्षमो यदि नोतिष्ठं कस्यचिद्देयं गुरुराज्ञां न च त्यजेत् कृष्णमुच्छिष्टमादाय नित्यमेव व्रजेदहि नानतरां प्रियं चैव न गर्वान्नापवावहु न नियाग परं ब्रूयात् गुरुराज्ञां विभावेत् प्रभु देव कुलेशान स्वामिन् राजन् कुलेश्वर इति संबोधने भीतो गुरुभावेन सर्वदा मुनिवे प्रन्न गौरवापि शुदैवा शापितो यदि कालमृत्युभयाद्वापि गुरुसन्ताति पार्वती अशक्त्या चिश्राद्या च अशक्त्या मुनिस्तथा गुरुशा प्रपन्नस्य रक्षणाय च कुत्रचित् मन्त्रराजमितं देवी गुरुरित्यक्षरद्वयं स्मृतिवेदार्थवाक्यानि गुरु साक्षात् परं पदं सत्कारमानपूजार्थ दण्डकाशाय धारणे स सन्न्यासिन वक्तव्य सन्न्यासी ज्ञानतत्पर विजानन्ति महावाक्यं गुरुश्चरणसेव्या ते वै सन्न्यासिनः प्रोक्ता इतरे वेशधारण ब्रह्म नित्यं निराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं यो दीपादीपान्तरं यथा गुरुप्रसादतः स्वात्मान्यात्मा समनिरीक्षणात् समता मुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते आ ब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं भावातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं सात्मसंस्थितं परात्परतरं ध्याये नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फटिके स्फटिकं रूपं दर्पणे दर्पणो यथा तथात्मानि चिदाकारमानन्दं सोऽहमित्युत रूपातीतं हि पुरुषं ध्याये चिन्मयहृदि तत्र स्वतीय भाव शृणु तत्कथयामि ते अजोहम मरोहंच अनाधिनिधन स्वयं अविकारचिदानंदो यणीयान् महतो महान् अपूर्व परम नित्यं स्वयं ज्योति निरामयं विरजं परमाकाशं ध्रुवानन्दमव्यम् अगोचरं तथा गम्यं नाम रूप विवर्जितं निशब्दं तु विजानीया स्वभावं ब्रह्म पार्वती यथा गन्ध स्वभावत्वं कर्पूर कुसुमादिषु शीतोष्णत्व स्वभावत्वं तथा ब्रह्मा च शाश्वतं यथा निज स्वभावेन कण्डले कण्टकादयाः सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म च शाश्वतं स्वयं तथा विदो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृंग इव ध्यानात् तथा भवति तादृश गुरुध्यानात् तथा स्वान्ते स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तौ सौनाथ संशयाः श्री पार्वती उवाच पिण्डं किं तन्महादेव पदं किं समुदारितं रूपातीतं च रूपं किमेतदाख्या हि शङ्कर श्रीमहादेव उवाच पिण्डं कुण्डलिनी शक्तिः पदं हंसमुदारितं रूपं बिन्दुरिति गेयं रूपातीतं निरञ्जनं पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीतेषु ये मुक्तास्ते न मुक्तानाथ संशय गुरोध्यानेनेति नित्यं देहि ब्रह्ममयो भवेत् स्थितश्च यत् कुत्रापि मुक्तौ सौनात्र संशयाः ज्ञानं वैराग्यम् ऐश्वर्यं यशः श्रीः स्वयमुदारितं षड्गुण ऐश्वर्युक्त श्री भगवान् श्री गुरुप्रिये गुरुर्शिवो गुरुर्देवो गुरुबन्धु शरीरिणां गुरुरात्मा गुरुर्जीवो गुरुरन्य न विद्यते एकाकिनी स्पृह शान्त चिन्ता सूर्या विवर्जित बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरुप्रसादादन्यत्र सुखं वेदान्तसम्मतं चार्वाकवैष्णवमते सुखं प्रभाकरे नहि गुरुपादान्तके यद्वत् सुखं नास्ति महीतले न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य मुनिरेकान्तवासिनः रसं ब्रह्म पिबेदच्च यो य परमात्मनि इन्द्रश्च मन्यते रङ्कैर्नृपाणां तत्का कथा एकेवाद्वितीयोऽहं गुरुवाक्येन निश्चिताः एवमभ्यसता नित्यं न सैव्यं वै वनान्तरम् अभ्यासानिमिषेणैव समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति किमावाहनमव्यक्ते व्यापके किं विसर्जनम् अमूर्तौ च कथं पूजा कथं ध्यानं निरामये गुरुविष्णु सत्त्वमयो राजा सच्चतुराननः तामसो रुद्ररूपेण
सृजत्यवति हन्ति च स्वयं ब्रह्ममयो भूत्वा तत्परन्वावलोकयेत् परात्परतरं न्यान्यत् सर्वं तन्निरामयं तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निष्प्रय शान्तः स्थिता वै तत्प्रसादतः लब्धं वा लब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टमानसं सर्वज्ञपदनित्याहु देहि सर्वमयो भुवि सदानन्द सदा शान्तो रमते यत्र कुत्रचित् यत्र वै तिष्ठते सोऽपि स देशः पुण्यभाजनं मुक्तस्य लक्षणं चैव तवाग्रे कृतं मया उपदेशस्त्वं देवी गुरुमार्गेण मुक्तः गुरु भक्तित्रात्यन्ता कर्तव्या वै मनीषिभिः नित्ययुक्ताश्रय सर्वो वेदकृत सर्ववेदकृत स्वपरज्ञानदाता च तं वन्दे गुरुमीश्वरं यतप्रदीता निगमा षडङ्गान्यागमा प्रिये अध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना निरस्त सर्वसन्देहो एकीकृत सुदर्शनं रहस्यं यो दर्शति भजामि गुरुमीश्वरं ज्ञानहीनो गुरुस्त्याजो मिथ्यावादी विडम्बकाः स विश्रान्तिं न जानाति परशान्तिं करोति किं शिलायाः किं परं ज्ञान शिलासङ्गप्रतारणे स्वयं तर्तुं न जानाति परं निरस्ता यत् कथं वन्दनीयास्ते कष्टं दर्शनादा भ्रान्तिकारकाः वर्जयेत्तान् गुरुन् दूरे धीर्यस्तु समाश्रयेत् पाखण्डिनः पाप्रता नास्तिका भेदबुद्धयाः स्त्रीरम्पटा दुराचारा कृतघ्नावृकवृत्तयाः कर्मभ्रष्टा क्षमानष्टा निर्गतकश्चैवादिनाः कामिनः क्रोधिनश्चैव हिंसा चण्डा षडस्तथा ज्ञानलुप्ता न कर्तव्या महापापस्थिता प्रिये एभ्यो विनो गुरुसेव्य एकभक्तया विचार्य च शिष्यादन्यत्र देवेशी न वदेद्यस्य कस्यचित् निराणां च फलप्राप्ति भक्तिरेभिः कारणं गूढादृढा च पीता च मौनेन सुसमाहिताः सकृत्कां गता वापि पञ्चधा गुरुरीरिताः सर्वं गुरुमस्वालब्धं सफलं पापनाशनं यद्यदात्मितं वस्तु तत्तद्द्रव्यं न वञ्चयेत् गुरुदेवार्पणं वस्तु तेन तुष्टोऽस्मि सुव्रते श्रीगुरो पादुकां मुद्रां मूलं मन्त्रञ्च गोपयेत् ततः स्मते नाथपादारविन्दं बुद्धिन्द्रियप्राणमनोवचोभिः यच्चिन्त्यते भावतयात्मयुक्तौ मुमुक्षुभिः कर्ममयोपशान्तिः अनेन यद्वद्वेत्कार्य तद् वदामि तव प्रिये लोकोपकारकं देवी लौकिकं तु विवर्जेत् लौकिकार्मतो यानि ज्ञानहीनो भवार्णवे ज्ञानभावे च सर्वं कर्म निष्कर्म शाम्यति इदं तु भक्तिभावेन पठन् वै शृणुयादपि लिखित्वा यत् प्रदातव्यं तत्सर्वं फलमश्नुते गुरुगीताम्यां देवी हृदये नित्यं विभावय महाव्याधिगते दुःखे सर्वदा प्रजपेन्मुदा गुरुगीताक्षरैकं तु मन्त्रराजमिदं प्रिये अन्ये च विदा मन्त्रा कला नार्हन्ति षोडशीम् अगाधं फलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी कालमृत्युहरा चैव सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहने वश्ये स्वयमेव जपेत् सदा कुशदुर्वासने देवी ह्यासने शुभ्रकम्बले अपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपे नित्य शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवाः वेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलं कृष्णाजिने ज्ञानसिद्धिर्मोक्ष श्रीव्याघ्रचर्मणि कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्बले आग्नेयां कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च उत्तरे शान्तिकामस्तु वश्ये पूर्वमुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च घनागमाः मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवराजं प्रियकरं राजानं वशमानयेत् मुखस्तम्भकरं चैव गुणानास्य वर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साध्येत् कार्यं नवग्रहमयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं सर्वशान्तिकरं नित्यं तथा वन्द्यासुपुत्रदम् अवैध्यव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयु आरोग्यम् ऐश्वर्यं पुत्रपौत्रविवर्धनं निष्कामजापि विद्वा पठेन मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते च निजन्मनि सर्वदुःखभयं विघ्नं नाशेतापहारकं सर्वबाधाप्रशमनं धर्मार्थकाममोक्षदं यं यं चिन्त्यते कामं तं तं प्राप्नोति निश्चितं काम्यानां कामधेनुर्वै कल्पिते कल्पपादपाः चिन्तामणि च चिन्तस्य सर्वमङ्गलकारणं लिखित्वा पूज्येदस्तु मोक्षश्रियं वाप्नुयात् गुरुर्भक्तिविशेषेण जापतेरिति सर्वदा जमन्ति शाक्तसौरा च गाणपत्या च वैष्णवाः शैवा पशुपता सर्वे सत्यं सत्यं न संशयाः अथ काम्यजपे स्थानं कथयामि वरानने सागरे वा सरितीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्य धात्रामूले वा मठे वृन्दावने तथा पवित्रे निर्मले देशे जपानुष्ठानोतोऽपि वा निर्वेदनेन मौनेन जपं स्तोत्रं समाचरेत् जाप्येन जयमाप्नोति जपसिद्धिं फलं तथा येन कर्म तदे सर्वं गर्हितस्थानमेव च शमशाने भूमौ वा वटमूले च कानने सिद्ध्यन्ते कानिके मूले च्यूतवृक्षस्य सन्निधौ पीतासनं मोहिने तु यासितं च विचारके खेयं शुक्लस्य शान्त्यर्थ वश्ये रक्तं प्रकीर्तितं जपं हीनासने कुर्वन् हीनकर्मफलप्रदं गुरुगीतां प्रयाणे
कारणे वा संग्रामे रिपुसङ्कटे जपन् जयमवाप्नोति मरणे मुक्तिदायकं सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रेण सञ्च गुरुमन्त्रो मुखे यस्य तस्या सिद्ध्यन्ति नान्यथा दीक्षा सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृतये गुरुगीताम्बसि स्नानं तत्त्वज्ञ कुरुते सदा एष एव सद्गुरु साक्षात् सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशय सर्वशुद्ध पवित्रौ स्वभावात् यत्र तिष्ठति तत्र देवगणा सर्वे क्षेत्रपीठे चरन्ति च आसनस्था शयनवा गुच्छन्तस्तिष्ठतो अपि वा अश्वारूढो गजारूढः सुषुप्ता जाग्रतोऽपि वा शुचिर्भूता ज्ञानवन्तो गुरुगीतां जापन्ते तस्य दर्शन संस्पर्शात् पुनर्जन्म न विद्यते समुद्रे वै यथा तोयं क्षीरे क्षीरं जले जलं भिन्ने कुम्भे यथाकाशं तथात्मा परमात्मनि तथैव ज्ञानवान् जीवं परमात्मनि सर्वदा ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशम् एवं विदो महायुक्तः सर्वत्र वर्तते सदा तस्मात् सर्वप्रकारेण गुरुभक्तिं समाचरेत् गुरुसन्तोषणादेव मुक्तं भवन्ति पार्वती आणिमादिषु भुक्तत्व कृपया देवी जायते साम्येन रमते ज्ञानी दिवा वा दिवानिशि एवं विधो महामौनि त्रैलोके समतामृजेत् अथ संसारिणः सर्वे गुरुगीता जपेन तु सर्वान् कामान् च भुञ्जन्ति ते सत्यं मम भाषितं सत्यं सत्यं पुनः सत्यं धर्मसाख्यं योदितं गुरुगीता समं स्तोत्रं नास्ति तत्त्वं गुरुपरं गुरुर्देवो गुरुर्धर्मो गुरुनिष्ठापरं तपः गुरुप्रतरं नास्ति त्रिवारं कथयामि ते धन्या माता पिता धन्यो गोत्रं धन्यं कुलाद्भवः धन्यां च वसुधा देवी यत्र स्यात् गुरुभक्तता आकल्पं जन्मकोटीनां यज्ञव्रत तपः क्रिया का सर्वा सफला देवी गुरुसन्तोषमात्रताः शरीरमिन्द्रियं प्राणस्वार्थं स्वजनबान्धवाः मात्रेः कुलं पितृकुलं गुरुमेव परम स्मरेत् मंदभाग्याशक्ता च ये जना नानुमन्वते गुरुसेवासुमुखा पच्यन्ते नरकेषु च विद्याधनं बलं चैव तेषां भाग्यनिरर्थकं येषां गुरुकृपा नास्ति यदो गच्छन्ति पार्वती ब्रह्मा विष्णुश्च रुद्रश्च देवा च पितृकिन्नराः सिद्धचारणयक्षा च अन्ये च मुनियोजनाः गुरुभावः परं तीर्थम् अन्यतीर्थनिरर्थकं सर्वतीर्थमयं देवी श्रीगुरुचरणाम्बुजम् कन्या भोगरता मंदा स्वैकान्तः पराङ्काः अतः परं मया देवी कथितन्न मम प्रिये इदं रहस्यमस्पृष्टं वक्तव्यं च वदानने सुगोप्यं च तवाग्रे तु ममात्म प्रीयते सति स्वामी मुखगणेशाद्यान् वैष्णवादीन् च पार्वती न वक्तव्यमहमये पादं स्पर्शं कुरुष्व मे अभक्ते वर्चके दुर्ते पाखण्डे नासिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरुवो बहवः सन्ति शिष्यवित्तापहारकाः तमेकं दुर्लभं मन्ये शिष्यवित्तापहारकं चातुर्यवान् विवेके च अध्यात्मज्ञानवान् शुचिः मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरुवो निर्मला शान्तां साधुभूमितभाषणाः कामक्रोधविनिर्मुक्ता सदाचारा जितेन्द्रियाः कृताया गुरुभक्तेस्तु वेदशास्त्रानुसारतः मुच्यते पातकात् घोरा गुरुभक्तो विशेषतः दुसंगम च परित्यज्य पापकर्म परित्यजे चित्तचिन्नमिदं यस्य तस्य दीक्षा विधीयते चित्तत्यागनियुक्तश्च क्रोध गर्व विवर्जिताः द्वैतभाव परित्यागी तस्य दीक्षा विधीयते एतल्लक्षणयुक्तत्वं सर्वभूतितेरतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते क्रियया चान्वितं पूर्वं दीक्षाजालं निरूपितं मन्त्रदीक्षामिदं साङ्गोपाङ्गं सर्वशिवोदितं क्रियाया साधिरहितां गुरुसायुज्यदायिनीं गुरुदीक्षां विना को वा गुरुत्वाचारपालकः शक्तो न चापि शक्तो वा दैशिकाङ्ग्री समाश्रयेत् तस्य जन्मासि सफलं भोग मोक्ष फलप्रदं संसार सागर समुद्धरणैकमन्त्र ब्रह्मादिदेव मुनिपूजित सिद्धमन्त्रम् दारिद्र्यदुःख भवरोगविनाशमन्त्रम् वन्दे महाभयहरं गुरुराजमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रम् ओम भूम भुवं स्व ओम नमस्ते रुद्रमन्यवतो ते खवे नमः बाहुभ्याम तते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनी तयानस्तनवाचन्तमया गिरिशन्ता विचाकजैः जामे कुङ्गरिशन्तस्ते विवृकसवे शिवाङ्गिरिततां कुरुमायि गोसेः पुरुखं जगत शिवेन वचसात्वा गिरिशाच्छावदामसि तथा न सर्वमिज्जगदख्मगु सुमनासत अथ बहुचतुर्विभक्ता प्रथमो दैव्यो विकगाहिं च सर्वान् जम्मयन् सर्वात् जातु धान्योदराचैः पराशुभ असौ जताम्रो अरुणोत्तमब्रू सुमङ्गल जय चैन गुरुद्राभितो दीक्षिताः सतशो वै खाकुहेडैमय सौ जोपसर्व
प्रति नीलग्रीवो विलोहितः उतैनङ्गोपाय दिष्णन्यदिष्णन्नुदार्जः सतिष्ठोमडयाति न नमोऽस्तु नीलग्रीवाय सहस्राख्याय यज्ञदुःखे अथो जे असतत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्यवनसमुभयोरात्नुर्जम् याचतयस्तैकवा पराता भगवो बपा विजन्धनुः कपर्दिनो विशल्यो बाणवान् उत अनेशन्नसजायिखवाबुरसनिखङ्गदिः जाते हेतिर्मीरुष्टमस्ते बभूवते धनुः तयास्मान् विश्व तत्स्वमैक्म्या परिभुज परिते धन्वनो हेतिरुस्मान् वृणक्तु विश्वतथो जतुरुसवारे स्मनिदयितम् अवतत धर्षगो सहस्राक्षयते खुदे निषेर्दिशल्यानां मुखा शिवो न सुमना भव नमस्तायुधायाना तथा दुष्णवे उभाभ्यामतुते नमो बाहुभ्यन्तवदन्मने मानो महान्तमुतमानोर्वकं मानोक्षन्तमुतमानुक्षितं मानोवधीः पितरं मोतमातरं मानः प्रियस्तन्मोर्धरीरिकः मानसोकेतरे मानयायुष्मानो गोकुमानो श्वेखुरीरिकः मानो वीरान्द्रभामिनो वधीरः विक्मन्तः सदमित्वा हवामहे हरि ओम सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपातः सभूमिगो सर्वतः त्योतिष्ठ दशाङ्गुलम् पुरुष एवेदगो सर्वं जद्भूतं जभाभ्यम् उतामितविशेषानो जदन्नेनातिरोहति एतावान् स महिमातो जायां च पुरुषः पादौ स विश्वाभूतानि त्रिपादशामृतं दिवि त्रिपादोर्धौदैत्पुरुषः पादौ शेखा भवत् पुनः ततो विखन्व्यक्रामसा शनानुशने अभि ततो विराट जायत विराजो अधिपुरुषः स जातो अतिरिक्तपश्चात् भूमिमथो पुरः तस्माद् सर्वौतः समृतं प्रकृताज्जम्मा पिशुंसांचकरे वायव्यानारण्या ग्राम्याच्यते तस्मात् सर्वौतरि च सामान्य जग्निरे छन्दागुस जग्निरे तस्मात् अजायत तस्मात् श्वाजायन्त जेके चोभयादत गावो जग्निरे तस्मात् जाता अजावयः तं जग्नम्बरे प्रोक्षण पुरुखं जातमग्रत तेन देवाय जन्त साध्यारे कैचसे तत्पुरुखं वै तदु कतिधाप्य कल्पयन्न मुखं किमशासीत् किं बाहु किमु रूपादौ चेते ब्राह्मणो समुखमासीत् बाहुराजन्यः कृतः ऊरोतदस्य जद्वैषः पद्भागशूद्रो अजायत चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत नाभ्यासीदन्तरिक्षगो शेषणो देवः समवर्तत पद्भ्यां भूमृदिशा श्रोत्रा तथा लोकांग अकल्पयन् यत्पुरुषेण हविका देवा जगन्मतनवत वसन्तोच्यासीदाज्यङ्ग्रेकमद्म शरदवेः सप्तास्यासन् परिदय स्त्री सप्तसमिदा कृताः देवा जगनन्तन्वाना वदन् पुरुखं पशुं जग्नेन जगन्मय जन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः ससन्ति यत्र पूर्वे साध्याः सन्ति देवाः हरि ओम ओम हिरण्यवर्णां हरणीं सुवर्णरजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्य नादप्रबोधिनीं श्रं देवीमुपवै श्रीर्मादेवी जुषितां कां सौस्मितां हिरण्यप्राकारां माद्रां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियं चन्द्रां प्रभासां यशसां जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मीर्मेनश्यतां तां वृणोमि आदित्यवर्णे तपसोदि जातो वनस्पति स्ववृक्षोत बिल्व तस्य फलानि तत्सानुजन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखाय कीर्ति च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं नद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठां मे लक्ष्मीं नाशयाम्यहम् अभूतिं मे समृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाच सत्यमशीमहे पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशाः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आप सृजन्तु सिग्धानि चिकलितवस्य मे गृहे नित्यदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रायकर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यः शुचि प्रियतो भूत्वा जुहुयादाजमनमहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायन्ये च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजात तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजात तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजात तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजात तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजा तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजा तस्मात् द्रविणन्धेहि चित्रम्ब ओम बृहस्पते अतियदर्जो अरिहाद्युमद्विभाति क्रतुमजनेखो जद्दीदय छवसरित प्रजा तस्मात् द्रविणन्धेहि चित्रम्ब ओम
देहि ब्रह्म ओम बृहस्पति अतिरजो अनिराजो मद्विवादितमजनेको यद्वेदाय समसरितो प्रजा चतुर्स्मात् सवेन देहि ब्रह्म ओम बृहस्पति अतिरजो अनिराजो मद्विवादितमजनेको यद्वेदाय समसरितो प्रजा चतुर्स्मात् सवेन देहि ब्रह्म ओम बृहस्पति अतिरजो अनिराजो मद्विवादितमजनेको यद्वेदाय समसरितो प्रजा चतुर्स्मात् सवेन देहि ब्रह्म ओम शांताकारं जगशयनं पद्मनाभं सुरेशं विश्वाधारं गगन सदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सच्चिदानन्दरूपाय विष्णोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः ॐ श्रीगुरुवे नमः महाविष्णवे नमो नमः अमृताभिषेकमस्तु वस्तु अमृताभिषेकः हमने जो भोग लगाया वो शिव मंदिर में बंद हो जाएगा यार चालू है ना?